ॐ मध्यमचरित्रस्य विष्णुऋषेः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोग ॐ अक्षस्रक्परशुङ्गदेशकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नानना सेवे सैरिवमर्दिनिमिह महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमबोध्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशाकथयामासुः देवाद्भिभवविस्तरम् सूर्येन्द्राग्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारां स स्वयमेवादितिष्ठते स्वर्गान्निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वक्कथितं सर्वम् अमरारिविचेष्टितं शरणं वः प्रपन्नास्मो वदस्तस्य विचिन्त्यता इत्थं निशम्य देवानां वचांसि मधुसूदन चकारकोपं शम्भुश्च भ्रुकुटे कुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्तत निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तच्चैक्यं समगच्छत अतीव तेजसकूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तदभून्नारी व्याप्तलोकत्रयं त्विषा यदभूच्छाम्भवं तेजः तेनाजायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा
सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण च भव वारुणेन च जंघोरो नितंबस्तेजसा भुवः ब्रह्मणस्तेजसा पादो तदंगुल्योर्कतेजसा वसूनां च करांगुल्यः कौबेरेण च नासिका तयास्तु दन्ता संभूता प्राजापत्येन तेजसा नयनत्रितयं जग्गे तथा पावक तेजसा भ्रुवो च संध्ययोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां संभवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशि समुद्भवा तां विलोक्यमुदं प्राप उर्मरा महिषार्दिता शूलं शूलाद्विनिष्कृष्य ददौ तस्यैपि नाकधृक् चक्रं च दत्तवान् कृष्ण समुत्पाद्य स्वचक्रत शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशन मारुतो दत्तवान् शापं बाणपूर्णे तथेशुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजा कालदण्डाद्यमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम् समस्तरोमकोपेषु निजरश्मीन्दिवाकर कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् शीरोदश्चामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरां सर्वबाहुषु नूपुरौ विमलौ तद्वत् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तावङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरःशुरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिप शेषश्च सर्वनागेशो महामणिविभूषितम् नागारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितानाद्भोच्चै साटहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभो चुक्षुभुः सकला लोका समुद्राश्च च कम्पिरे चचालवसुधा चेलुः
सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संशुद्धं त्रैलोक्यममरारयः सन्नद्धाखिल सैन्यास्ते समुत्तस्तुरुधायुधा आक्किमेतदिति क्रोधा आभाष्य महिषासुरः अभ्यदावततं शब्दम् अशेषैरसुरैर्वृता सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रांत्या नतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्ज्ञानिस्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततप्रववृते युद्धं तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तये आदीप्तदिगन्तरम् महिषासुरसेनानी चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यै चतुरङ्गबलान्विता रथानां युतैः षड्भिः उदग्राक्षो महासुरः अयोध्यतायुतानां च सहस्रेण महानो पञ्चाशद्भिश्च नियुक्तैः असिलो मा महासुरः अयुतानां शतैः षड्भिः बाष्कलो युयुधे रणे गजवाजिसहस्रौघैः अनेकैः परिवारितः वृतोरथानां पोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागः यैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तो रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवि ततस्थानि शस्त्राण्यस्त्राणि चण्डिके लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणि अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरि सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरि चचारासुरसैन्येषु वनेष्विबहुताशन निःश्वासानुमुचे यांश्च युध्यमानारणेऽम्बिका त एव सद्य सम्भूता गणा शतसहस्रशः युयुधुस्ते परशुभिः भिन्दिपालासि पट्टिशैः
नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिता अवादयन्त पटहान् गणाशंखांस्तथा परे मृदंगाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमासुरा पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुविपाशेन बद्ध्वा चान्यानकर्षय केचिद्विधा कृतास्तीक्ष्णै खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुविशैरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसे निरन्तरा शरौघेण कृता केचिद्रणाजिरे शेनानुकारिण प्राणान् मुमुचुस्त्रिदशार्दनाः केशांश्चिद्वाहवश्छिन्ना छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्वपरे पेतुरुर्व्यां महासुराः एकबाहक्षिचरणाः केचिद्देव्याद्विधा कृताः छिन्नेऽपि चान्ये शिरसे पतिता पुनरुत्थिताः कबन्धायुयुधुर्देव्या गृहीत परमायुधाः नृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तष्टिपाणय तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनाकाश्वैः असुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्रा भूत्समारण शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिना क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्येषयं यथा वह्निः तृणदारुमहाचयम् स च सिंहो महानादम् उत्सृजन्धुतकेसर शरीरेभ्यो मरारीणाम् असूनिव विचिन्वते देव्यागणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुषुर्देवा पुष्पवृष्टिमुचो दिवि ओमिति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्मे महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः।